श्रीभगवानुवाच अहमेवास्म्येवाग्रे नान्यद्यत्सत्सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यद्यत्सत्सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यद्यत्सत्सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यद्यत्सत्सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यद्यत्सत्सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूते
भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यत् सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यत् सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यत् सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यत् सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे
नान्यत् यत् सत् सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यत् यत् सत् सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यत् यत् सत् सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यत् यत् सत् सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यत् यत् सत् सत्परम् पश्चादहं यदेतच्च योऽवशिष्यत् सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि
तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्याम् यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यत् सत्परम् पश्चादहं यदेतच्च यो वशिष्यति सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्याम् यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। श्री भगवानुवाच अहमेवास्म्येवाग्रे नान्यत् सत्परम् पश्चादहं यदेतच्च यो वशिष्यति सोऽस्म्यहम् ऋत्यर्थ यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथात्मः यथा महान्ति भूतानि भूतेषु चावचेष्वनु परविष्टान्यपरविष्टानि तथा तेषु न तेष्वहम् तावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्याम् यत्स्यात् सर्वत्र सर्वदा। हरि ओम तत्सत्। राधे कृष्ण।